अस्मत् श्री गुरुचरणारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। चूडामणीकृतविदुः वलयीकृतवासुकिः भवो भवतुपद्याय लीलाताण्डवपण्डितः। इदानीं सन्निकर्षविषये वक्तुम् आरभते ग्रन्थकारः। विषयेन्द्रियसम्बन्धः व्यापारः सोऽपि षड्विधः इत्युक्तं। विषयैः सह यदा इन्द्रियस्य सम्बन्धः सन्निकर्षः भवति, व्यापारः भवति, सन्निकर्षः व्यापारः तज्जनकः इन्द्रियः भवति। यदा विषयेन्द्रियसम्बन्धः व्यापारः सोऽपि षड्विधः, सः षड्विधः भवति। द्रव्यग्रहस्तु संयोगात्, यद् द्रव्यग्रहणं द्रव्यस्य प्रत्यक्षं भवति तत् संयोगसम्बन्धेन भवति। द्रव्येषु समवेतानां संयुक्तसमवायतः, द्रव्येषु यः समवायसम्बन्धेन वर्तते तेषां तु संयुक्तसमवायसम्बन्धेन सन्निकर्षेण भवति इति। तदा तत् समवायतः तत्रापि समवेतानाम् इत्युक्ते यद् द्रव्ये समवेतं भवति तत्र पुनः समवायसम्बन्धेन वर्तते, तत्र संयुक्तसमवेतसमवायः भवति इति। शब्दस्य समवायतः, शब्दः श्रोत्रविवरवर्ती आकाशे यद्वर्तते शब्दः तत् समवायसम्बन्धेन वर्तते। तद्वृत्तीनाम् इत्युक्ते शब्दत्वादिकं कत्वं खत्वं घत्वं सर्वं वर्तते खलु, तत् समवेतसमवायेन वर्तते। प्रत्यक्षं समवायस्य विशेषणतया भवेत्, विशेषणतया तद्वत् अभावानां द्रहो भवेत्। अभावानां कथं भवति विशेषणतया इति, तदेव समवायस्य विशेषणतया प्रत्यक्षं कथं भवति इति। यदि स्यात् उपलभ्येत इत्येवं यत्र प्रसज्यते, एवमादीनि व्याख्यां करोति अतः ग्रन्थकारः। विषय इन्द्रिय इति व्यापारः सन्निकर्षः अत्र वर्तते। अत्र यदुच्यते व्यापारः इति स एव सन्निकर्षः। षड्विधं सन्निकर्षम् उदाहरणद्वारा प्रदर्शयति द्रव्यग्रहः इति। द्रव्यप्रत्यक्षम् इन्द्रियसंयोगजन्यम्। द्रव्यप्रत्यक्षम् इत्युक्ते द्रव्यस्य प्रत्यक्षम् यदि करणीयं चेत् इन्द्रियसंयोगजन्यम्। यदा इन्द्रियं तत्र द्रव्येण संयुक्तः भवति तदेव द्रव्यप्रत्यक्षः भवति। केवलम् एवमेव वदामः, द्रव्यप्रत्यक्षं प्रति संयोगः कारणं, द्रव्यप्रत्यक्षं प्रति इन्द्रियसंयोगः एव कारणम् इति वदामः खलु। वदामः चेत् द्रव्यसमवे वदामः चेत् अस्माकं बाधा कुत्र भवति सर्व इत्युक्ते, यतः त्वक् वर्तते खलु, त्वगिन्द्रियं वर्तते, त्वगिन्द्रियः वायोः सम्बन्धात् प्रत्यक्षः वायुः वर्तते। वायुः अपि द्रव्यप्रत्यक्षमेव खलु। वायोः प्रत्यक्षं त्वगिन्द्रियसंयोगात् भवेत् खलु, प्रत्यक्षं भवेत् खलु, तत्र संयोगः, तत्र एवं बाधा भवति। तदेव द्रव्यसमवेतप्रत्यक्षम् इन्द्रियसंयुक्तसमवायजन्यं। द्रव्यसमवेतप्रत्यक्षं द्रव्ये यत् समवेतेन वर्तते। अदा यदि द्रव्यं घटः स्यात्, घटे रूपं वर्तते चेत् द्रव्ये समवेतेन वर्तते खलु। घटः चक्षुस्संयुक्तः सन्निकर्षेण घटस्य प्रत्यक्षं भवति। घटे वर्तमानं रूपं द्रव्यसमवेतप्रत्यक्षम् इन्द्रियसंयुक्तसमवायजन्यम् इति वक्तुम् आरभते ग्रन्थकारः। तदनन्तरं किं वदति इति पश्यामः। वस्तुतस्तु द्रव्यचाक्षुषं प्रति चक्षुस्संयोगः कारणम्। द्रव्यचाक्षुषं प्रति चक्षुषं, द्रव्यप्रत्यक्षं प्रति द्रव्यचाक्षुषं प्रति चक्षुषा यदि प्रत्यक्षं भवेत् चेत् तत्र द्रव्यचक्षुः संयोगः भवेत्। तदेव खलु सन्निकर्षः भवेत्। संयोगसन्निकर्षः तत्र भवेत् इन्द्रियेण सह। यदि द्रव्यसमवेतचाक्षुषं प्रति चक्षुस्संयुक्तसमवायः कारणं। द्रव्ये समवेतचाक्षुषं, द्रव्ये समवेतं किं भवति, यदि घटः द्रव्यं, घटे रूपं, द्रव्ये समवायं सत् वर्तते खलु। अतः द्रव्यसमवेतचाक्षुषं प्रति किं भवति, चक्षुः संयुक्तसमवायः कारणं। चक्षुः घटेन सह संयुज्यते, अतः तत्र संयोगसन्निकर्षः वर्तते। तदनन्तरं यद् घटे रूपं वर्तते समवायेन तद्दर्शनार्थं तत्प्रत्यक्षार्थं संयुक्तसमवायः कारणं भवति इत्युक्तम्। द्रव्यसमवेतचाक्षुषं प्रति चक्षुस्संयुक्तसमवेतसमवायः कारणं। यदि द्रव्यं वर्तते, द्रव्यं घटः पटः किमपि स्वीकर्तुं शक्यते। यदि द्रव्ये समवेतचाक्षुषं प्रति द्रव्यं संयुक्तं भवति खलु, चक्षुस्संयुक्तं तु भवत्येव। चक्षुस्संयुक्तानन्तरं द्रव्ये समवेतं भवति रूपं। यदि रूपे
समवायितं भवति समवायसम्बन्धेन वर्तते रूपत्वं तादृशरूपत्वप्रत्यक्षार्थं किं भवेत् चक्षुः संयुक्त समवेत समवायः कारणं भवति एवम् अन्यत्रापि विशिष्यैव कारणीयकारणभावः विशिष्य यदा एवं विशिष्य इत्युक्ते प्रत्येकतया वक्तव्यं यदि केवलं द्रव्यप्रत्यक्षं प्रति इन्द्रियसंयोगः कारणं तदेव द्रव्यचाक्षुषं प्रति चक्षुसंयोगः कारणं द्रव्यसमवेतचाक्षुषं प्रति चक्षुसंयुक्तसमवायः कारणम् इति नास्ति प्रत्येकं तु यदि वदामः विशिष्यैव कार्यकारणभावः तत्र दर्शनीयं भवति अन्यथा बाधा स्यात् परन्तु पृथिवी परमाणुनीले नीलत्वं पृथिवी परमाणु पृथिवीत्वं च चक्षुषा कथं न गृह्यते तत्र परम्परया उद्भूतसम्बन्धस्य महत्त्वसम्बन्धस्य च सत्त्वात् इति पूर्वपक्षं वदः यदि वयं वदामः द्रव्यचाक्षुषं प्रति चक्षुसंयोगः कारणम् इति वदामः पृथिवीत्वं तदा किं भवति पृथिवीत्वपरमाणौ द्रव्यचक्षुः संयुज्यते चक्षुसंयुक्तता भवति तत्र परमाणु नीले नीलवर्णं वर्तते चेत् तत्र नीलत्वं पृथिवीपरमाणौ पृथिवीत्वं पृथिवीपरमाणौ नीलत्वम् अथवा पृथिवीपरमाणौ पृथिवीत्वं चक्षुषा कथं न गृह्यते यथा तत्र द्रव्यमपि वर्तते चक्षुसन्निकर्षः अपि वर्तते तदा तु प्रत्यक्षं भवेत् खलु इति तेषां वादः तत्र परम्परया उद्भूतरूपसम्बन्धस्य महत्त्वसम्बन्धस्य च सत्त्वात् वयं वदामः तत्र महत्त्वं नास्ति उद्भूतसम्बन्धं नास्ति आलोकसंयोगः नास्ति इति वदामः चेत् तदा वदन्ति ते परम्परसम्बन्धया परम्परसम्बन्धेन परम्परसम्बन्धः इत्युक्ते तत्र कथं ते गृह्यते यदि द्रव्यचाक्षुषं वर्तते द्रव्यप्रत्यक्षं वर्तते द्रव्यप्रत्यक्षं विषयतासम्बन्धेन द्रव्ये आनीयते द्रव्ये तु स्वाश्रयसमवायसम्बन्धेन महत्त्वं वा उद्भूतत्वं वा आलोकसंज्ञा सर्वम् आनेतुं शक्यते खलु तदा परम्परया उद्भूतरूपसम्बन्धस्य वा महत्त्वसम्बन्धस्य वा तत्र सत्त्वात् तदा तत्र पृथिवीत्वपरमाणु नीले नीलत्वं किमर्थं न गृह्यते पृथिवीत्वं किमर्थं न गृह्यते पृथिवीपरमाणु यदि घटे पृथिवीत्वं गृह्यते खलु घटे पृथिवीत्वं वर्तते खलु तदा घटे पृथिवीत्वं वर्तते चेत् तदा तदेव घटे पृथिवी घटे यत् परमाणुः वर्तते तदेव खलु पृथिवीपरमाणुः अपि वर्तते तत्र तदेव खलु तत्र पृथिवीत्वं दृश्यते चेत् अत्र किमर्थं न दृश्यते इति तदा हि नीले नीलत्वं जातिः एकैव घटनीले परमाणुनीले च वर्तते यदि नीले नीलत्वं वदामः यदि परमाणुप्रदेशे यदि घटं स्वीकुर्मः घटे नीलरूपम् अस्ति चेत् तत्र नीलत्वरूपं तु दृश्यते खलु प्रत्यक्षं भवति खलु तदा भवति चेत् घटनीले परमाणुनीले अन्तरं वर्तते वा द्वयमपि नीलमेव खलु कदा तु भेदः नास्ति खलु इति तेषां वादः तथा च महत्त्वसम्बन्धः घटनीलम् आदाय वर्तते उद्भूतसम्बन्धः तु उभयम् आदाय एव वर्तते महत्त्वसम्बन्धः तत्र घटनीलवर्णे तत्र यदि महत्त्वसम्बन्धः अस्ति इति वदामः वा नास्ति इति वदामः इति परम्परासम्बन्धया स्वीकर्तुं शक्यते इति चेत् उद्भूतरूपसम्बन्धः उभयम् आदाय एव वर्तते उभयम् आदाय घटनीलं नीलत्वम् उभयम् आदाय एव वर्तते एवं पृथिवीपरमाणौ पृथिवीत्वेपि घटादिकम् आदाय महत्त्वसम्बन्धः बोध्यते पृथिवीपरमाणौ पृथिवीत्वं वर्तते इति चेत् तत्र घटः वर्तते घटादिकम् आदाय महत्त्वसम्बन्धः बोध्यः स्वीकर्तुं शक्यते खलु यदि घटे अस्माकं द्रष्टुं शक्यते नीलं वा नीलत्वं वा पृथिवी वा पृथिवीत्वं वा तदा अत्रापि एवमेव महत्त्वसम्बन्धः उद्भूतसम्बन्धः स्वीकर्तुं शक्यते खलु इत्युक्ते एवं वायौ तदीयस्पर्शादौ च सत्तायाः चाक्षुषप्रत्यक्षं स्यात् यदि सत्ताजातिः वर्तते खलु सत्ताजातिः कुत्र वर्तते द्रव्यगुणकर्मसु वर्तते वायुः द्रव्यमेव खलु अतः वायौ तदीयस्पर्शादौ वायौ यत् स्पर्शः भवति तत् त्वचा तु गृह्यते एव स्पर्शत्वमपि त्वचा तु गृह्यते एव किन्तु चाक्षुषप्रत्यक्षं भवति वा इत्युक्ते न भवति किमर्थं न भवति सत्तायाः तत्र चाक्षुषप्रत्यक्षं स्यात्
तत्रापि परम्परासम्बन्धेन उद्भूतरूपसम्बन्धं वा उद्भूतत्वं वा या महत्त्वं वा स्वीक्रियते। किमर्थं न चाक्षुषं प्रत्यक्षं न भवेत् इति। सत्तावान् वायुः सत्ता चाक्षुष प्रत्यक्षं विषयतासम्बन्धेन सत्तायाम् आनीयते। तदा महत्त्वम् उद्भूतरूपं स्वाश्रय समवाय सम्बन्धेन आनीयते। तदा तु वर्तते खलु यदि स्वाश्रयः वायुः तत्र उद्भूतरूपं नास्ति इति यदि वदामः तत्र स्वाश्रयः घटमिति स्वीकुर्मः। स्वाश्रय समवेतसमवायेन सत्ताजातिः वर्तते खलु, तादृशं तु तत्रापि प्रत्यक्षं स्यात् इति पूर्वपक्षिणः वादः। तस्मात् उद्भूतरूपावच्छिन्न महत्त्वावच्छिन्न चक्षुस्संयुक्तसमवायस्य द्रव्यसमवेतचाक्षुषप्रत्यक्षे अतः किं वदामः, प्रत्येकं विशिष्य सर्वेषामपि एकमेव एवं वदामः न। द्रव्यचाक्षुषं प्रति चक्षुसंयोगः कारणं, द्रव्यचाक्षु समवेतचाक्षुषं प्रति चक्षुसंयुक्तसमवायः कारणम् इति न वदामः। अतः वयं किं वदामः तत्र तस्मात् उद्भूतरूपावच्छिन्न महत्त्वावच्छिन्न चक्षुसंयुक्तसमवायस्य द्रव्यसमवेतचाक्षुषप्रत्यक्षे कारणम् इति वदामः। कार्यं किं भवति, उद्भूतरूपावच्छिन्न महत्त्वावच्छिन्न चक्षुस्संयुक्तसमवायः तत्र कारणं वर्तते। कस्य कार्यं किं भवति, द्रव्यसमवेतचाक्षुषप्रत्यक्षं भवति। यदि पृथ्वीत्वप्रत्यक्षं परमाणु यदि पश्यामः, परमाणु पृथ्वीत्वप्रत्यक्षं विषयतासम्बन्धेन पृथ्वीत्वं तत्र आनीयते चेत् पृथ्वीत्वे चक्षुस्संयुक्तः वर्तते खलु। अतः चक्षुसम्यक्तता वर्तते चेत् तत्र प्रत्यक्षं भवेत् खलु। इत्युक्ते तत्र केवलं चक्षुसन्निकर्षः एव नास्ति, संयुक्तसन्निकर्षः एव नास्ति, उद्भूतरूपत्वम् उद्भूतरूपावच्छिन्नत्वं महत्त्वावच्छिन्नत्वं तादृश चक्षुसंयुक्त समवायस्य आवश्यकता वर्तते, विशिष्टस्य वर्तते। ताद्भुत उद्भूतरूपं यद्यपि परमाणु वर्तते इति स्वीक्रियते चेदपि तत्र महत्त्वं वर्तते वा इत्युक्ते न वर्तते। अतः परमाणु महत्त्वं नास्ति। परमाणुः यद्यपि चक्षुस्संयुक्तः भवति, उद्भूतरूपमपि यदि अङ्गीक्रियते चेदपि महत्त्वं तु नास्ति तत्र। तादृश अतः तत्र प्रत्यक्षं न भवति। तादृश चक्षुस्संयुक्तसमवेतसमवायस्य द्रव्यसमवेतसमवेतचाक्षुषे कारणत्वं वाच्यं। यदि द्रव्यसमवेतसमवेतचाक्षुषे कारणत्वं किं वाच्यं भवति, तादृशचक्षुस्संयुक्तसमवेतसमवायस्य। तादृश इत्युक्ते उद्भूतरूपावच्छिन्न महत्त्वावच्छिन्न चक्षुस्संयुक्तसमवेतसमवायस्य अस्माकं द्रव्यसमवेतसमवेतचाक्षुषे कारणत्वं वदामः। पृथ्वीपरमाणुनीलप्रत्यक्षम् इति वदामः। यदि वदामः चेत् परमाणुनीलत्वं खलु तत्र विषयतासम्बन्धेन आनीयते। परमाणुनीलत्वे चक्षुस्संयोगः संयुक्तः इति न भवति चेत् भवति, तदा तत्र उद्भूतत्वमपि स्यात्। उद्भूतावच्छिन्न महत्त्वावच्छिन्न चक्षुस्संयुक्तसमवायः यदि वर्तते चेत् तदेव तस्य प्रत्यक्षं भवेत्। परमाणु उद्भूतरूपमस्ति, महत्त्वं नास्ति, अतः तत्कारणात् नीलत्वं तत्र न प्रतीयते। एवं प्रत्येकस्य विशिष्य एवं वक्तव्यं भवति। साधारणतया एकसूत्रकथनेन तु बाधा तु भवत्येव। इत्थञ्च परमाणुनीलादौ न नीलत्वादिग्रहः परमाणु चक्षुस्संयोगस्य महत्त्वावच्छिन्नत्व अभावात्। तत्र महत्त्वावच्छिन्नत्वं न वर्तते चक्षुस्संयोगस्य तत्र। अतः परमाणुनीलत्वे चक्षुसंयोगस्य महत्त्वावच्छिन्नत्वम् उद्भूतरूपावच्छिन्नत्वं तु भवितुम् अर्हति, किन्तु महत्त्वावच्छिन्नं न भवति इति कारणात्। एवं वायुवादौ न सत्तादिचाक्षुषं। वायुवादौ अपि यदि तत्र स्वाश्रयसमवेतसमवायसम्बन्धेन स्वीकर्तुं शक्यते इति पूर्वपक्षेण उक्तं खलु। इदानीं तत्र वयं किं वदामः, उद्भूतावच्छिन्नत्वं महत्त्वावच्छिन्नत्वं तादृशचक्षुस्संयुक्तसमवायस्य कारणम् इति वदामः खलु। तदा एवं वायुवादौ सत्ताचाक्षुषम् इति वदामः चेत् सत्ताचाक्षुषं तत्र चक्षुस्संयोगस्य रूपावच्छिन्नत्व अभावात्। रूपावच्छिन्नत्वं नास्ति खलु तत्र। अत्र उपरि किञ्चित् अन्यदुक्तं, द्रव्यसमवेतचाक्षुषप्रत्यक्षे संयुक्त तादृशचक्षुस्संयुक्त। तादृश इत्युक्ते उद्भूतरूपावच्छिन्नं।
महत्वावच्छिन्न चक्षुसंयोगस्य अत्र चक्षुसंयोगस्य महत्वावच्छिन्नत्वाभावात् वायुवादौ न सत्तादिचाक्षुषं यतः तत्र चक्षुसंयोगस्य रूपावच्छिन्नत्वाभावात् रूपावच्छिन्नत्वं नास्ति उद्भूतरूपावच्छिन्नत्वं तत्र वर्तते वक्तुं न शक्यते अतः वायुरपि तत् प्रत्यक्षं नास्ति इति उक्तम् आसीत् एवं यत्र घटस्य मध्यावच्छेदेन आलोकसंयोगः चक्षुसंयोगस्तु बाह्यावच्छेदेन तत्र घटप्रत्यक्ष अभावात् आलोकसंयोगावच्छिन्नत्वं चक्षुसंयोगे विशेषणं देयं यदि अन्धकारे घटः वर्तते चेत् यद्यपि चक्षुसंयुक्तः भवति घटः तदा चक्षुसंयोगस्तु मध्यावच्छेदेन आलोकसंयोगः अपि तत्र स्वीकरणीयं भवति आलोकसंयोगावच्छिन्नत्वमपि तदा बाह्यावच्छेदेन तत्र घटप्रत्यक्षाभावात् संयोगावच्छिन्नत्वं चक्षुसंयोगे विशेषणं दीयं यदा अत्र अस्माभिः वायौ उद्भूतरूपत्वावच्छिन्नत्वं दत्तं यदा तत्र महत्वावच्छिन्नत्वं परमाणुनीलादौ दत्तं तदैव यदि घटस्य मध्यावच्छेदेन आलोकसंयोगः चक्षुसंयोगस्तु बाह्यावच्छेदेन यद्यपि बाह्यावच्छेदेन तत्र घटेन सह चक्षुसंयोगः भवति किन्तु तत्र आलोकसंयोगः नास्ति इति कारणात् तत्र आलोकसंयोगावच्छिन्नत्वमपि निवेशनीयं भवति एवं विशेषणं दत्तं चेत् तत्र बाधा न भवति एवं द्रव्यस्पार्शनप्रत्यक्षे त्वक्संयोगः कारणं द्रव्यस्पार्शनप्रत्यक्षे स्पार्शनप्रत्यक्षे चक्षुप्रत्यक्षं तु तत्र उक्तं खलु इदानीं द्रव्यस्पार्शनप्रत्यक्षे त्वक्संयोगः कारणं द्रव्यसमवेतस्पार्शनप्रत्यक्षे त्वक्संयुक्तसमवायः कारणम् एवमेव खलु यत्र त्वक्संयोगः वर्तते तत्र यत् समवेतसमवायेन वर्तते तत् भवति त्वक्संयुक्तसमवायः भवति खलु द्रव्यसमवेतस्पार्शनप्रत्यक्षे त्वक्संयुक्तसमवेतसमवायः कारणं यदि द्रव्यं भवति त्वक्संयुक्तं भवति त्वक्संयुक्ते यत् समवायेन वर्तते यदा द्रव्यसमवेतसमवायेन वर्तते तस्मिन् यत् समवायेन वर्तते त्वक् संयुक्त समवेत समवायः कारणं भवति अत्रापि एवमेव साधारणेन नियमः वक्तुं न शक्यते अत्रापि अस्माभिः महत्वावच्छिन्नत्वम् उद्भूतस्पर्शावच्छिन्नत्वम् अपि पूर्ववदेव बोध्यम् अत्रापि वक्तव्यमेव भवति अन्यथा बाधा स्यादेव तदा स्वाश्रयसम्बन्धेन तत्र उद्भूतत्वं वा महत्तत्वं वा या आलोकसंयोगत्वं वा स्वीकर्तुं न शक्यते यदा पूर्वपक्षिणा उक्तम् अतः सर्वत्रापि यत्र महत्त्वं नास्ति तत्र महत्वावच्छिन्नत्वं देयं यत्र उद्भूतरूपत्वं नास्ति तत्र उद्भूतावच्छिन्नत्वं नास्ति इति उद्भूतावच्छिन्नत्वं निवेशनीयं यत्र आलोकसंयोगः नास्ति तत्र आलोकसंयोगाभावत्वं तत्र संयोगावच्छिन्नत्वम् इति निवेशनीयं तत्र अवच्छिन्नत्वं निवेशनीयं भवति एवं गन्धप्रत्यक्षे घ्राणसंयुक्तसमवायः गन्धसमवेदस्य घ्राणजन्यप्रत्यक्षे घ्राणसंयुक्तसमवेदसमवायः संयुक्तसमवायः यदा संयुक्तं भवति घ्राणः तत् घ्राणसंयुक्तं भवति घ्राणसंयुक्ते यत् समवायेन वर्तते घ्राणसंयुक्तसमवायः गन्धः गुणः खलु द्रव्ये एव भवति खलु पृथिव्यां गन्धः वर्तते चेत् घ्राणसंयुक्तं यदि पृथिवी भवति तत्र पृथिव्यां समवायसम्बन्धेन गन्धः वर्तते तद् भवति घ्राणसंयुक्तसमवायः गन्धसमवेतस्य घ्राणजन्यप्रत्यक्षे घ्राणसंयुक्तसमवेतसमवायः गन्धसमवेतस्य पुनः घ्राणजन्यप्रत्यक्षं भवेत् इति चेत् पृथिवी संयुक्तेन वर्तते गन्धः समवायेन वर्तते गन्धत्वं समवेतसमवायेन वर्तते इति कारणात् तत्र घ्राणसंयुक्तसमवेतसमवायः कारणं भवति एवं रसप्रत्यक्षे रसनासंयुक्तसमवायः रसः यदि प्रत्यक्षं स्यात् रसनायां तत्र रसनायां रसः इत्युक्ते जलस्य प्रत्यक्षं प्रथमं भवेत् संयुक्तं भवेत् रसनायाः जलप्रत्यक्षं प्रथमं भवेत् संयुक्तः भवेत् तत्र रसना समवायसम्बन्धेन वर्तते इति कारणात् रसना संयुक्तसमवायः भवेत् रसना समवेतरासनप्रत्यक्षे पुनः तत्र रसत्वं स्वीक्रियते चेत् रसना संयुक्तसमवेतसमवायः कारणम्
तदा शब्दप्रत्यक्षे श्रोत्रावच्छिन्नसमवायः कारणं श्रोत्रावच्छिन्न कर्णसुष्ठुल्या श्रोत्रविवरवर्ती भागः आकाशः वर्तते खलु तत्र श्रोत्रावच्छिन्नसमवायः कारणं शब्दसमवेतश्रावणप्रत्यक्षे यदि शब्दे शब्दत्वं खत्वं घत्वं हत्वं किमपि तत्र स्वीक्रियते चेत् तत्प्रत्यक्षार्थं श्रोत्रावच्छिन्नसमवेतसमवायः कारणम् इत्युक्तम् अत्र सर्वं प्रत्यक्षं लौकिकं बोध्यम् अत्र यद्यपि प्रत्यक्षम् उक्तं लौकिकप्रत्यक्षविषये एव उक्तं न तु अलौकिकप्रत्यक्षविषये किञ्चिदपि उक्तं वक्ष्यमाणलौकिकप्रत्यक्षम् इन्द्रियसंयोगादिकं विनापि भवति इदानीं वक्ष्यमाणम् अलौकिकप्रत्यक्षं लौकिकप्रत्यक्षं तु इन्द्रियार्थसन्निकर्षेणैव भवति वक्ष्यमाणम् अलौकिकप्रत्यक्षं तु इन्द्रियसंयोगादिकं विनापि भवति एवम् आत्मनः प्रत्यक्षे मनस्संयोगः आत्मनः प्रत्यक्षे किं भवति कारणं मनस्संयोगः यदि मनसा सह आत्मा संयुज्यते चेत् आत्मनः प्रत्यक्षं भवति आत्मसमवेत मानसप्रत्यक्षे आत्मसमवेतमानसप्रत्यक्षे यदि सुखदुःखादिकं बोध्यं चेत् तत्र मनस्संयुक्तसमवायः आत्मसमवेतमानसप्रत्यक्षे इत्युक्ते सुखत्वं दुःखत्वम् इत्यादिकं बोध्यं चेत् आत्मसमवेतमानसप्रत्यक्षे मनस्संयुक्तसमवेतसमवायः कारणं भवति अभावप्रत्यक्षे समवायप्रत्यक्षे च इन्द्रियसम्बन्धविशेषणता हेतुः भवति वैशेषिकमते तु समवायः न प्रत्यक्षः अत्र यद्यपि विशेषणता नानाविधा अस्मिन् विषये अभावप्रत्यक्षविषये ग्रन्थकारः अग्रे वदत्येव धन्यवादाः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्।